श्रीगणेशाय नमः। ॐ श्रीवेदपुरुषाय नमः। अथ राहुस्तोत्रम्। राहुर्दानव मन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः बिन्दुतुदः सैहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठेत् श्रोतमुत्तमम् सततं पठेत् यस्तु जीवेत् वर्षशतं नरः राहुर्दानव मन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः बिन्दुतुदः सैहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठेत् श्रोतमुत्तमम् सततं पठेत् यस्तु जीवेत् वर्षशतं नरः राहुर्दानव मन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः बिन्दुतुदः सैहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठेत् श्रोतमुत्तमम् सततं पठेत् यस्तु जीवेत् वर्षशतं नरः राहुर्दानव मन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः बिन्दुतुदः सैहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दृष्टो रक्तनेत्रो
नेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठेत् श्रोतमुत्तमम् सततं पठेत् यस्तु जीवेत् वर्षशतं नरः राहुर्दानव मन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायिराकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः बिन्दुतुदः सैहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठेत् श्रोतमुत्तमम् सततं पठेत् यस्तु जीवेत् वर्षशतं नरः राहुर्दानव मन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायिराकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः बिन्दुतुदः सैहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठेत् श्रोतमुत्तमम् सततं पठेत् यस्तु जीवेत् वर्षशतं नरः राहुर्दानव मन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायिराकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः बिन्दुतुदः सैहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठेत् श्रोतमुत्तमम् सततं पठेत् यस्तु जीवेत् वर्षशतं नरः राहुर्दानव मन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः
ग्रहराजसुधापायिराकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः बिन्दुतुदः सैहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठेत् श्रोतमुत्तमम् सततं पठेति यस्तु जीवेत् वर्षशतं नरः। श्रीगणेशाय नमः। ॐ अस्य श्री पंचमुखहनुमत कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुखविराट् हनुमान देवता ह्रीं बीजं ह्रीं शक्तिः क्रौं कीलकं क्रूं कवचं क्रें अस्त्राय फट्। श्रीगरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं विपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दृष्टाकरालवदनं भ्रिकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनं पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं शोकरं वक्त्रं कृष्णदीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं भयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तत्स्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशं कुशपर्वतं मुष्टिकौमोदकीं वृक्षं धारयन्तं कमण्डलुं हिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान् यायुधजालानि धारयन्तं भजाम्यहं प्रीतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरं धरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चाशमच्युतमनेकं विचित्रवर्णवक्त्रं। श्रीगणेशाय नमः। ॐ अस्य श्री पंचमुखहनुमत कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुखविराट् हनुमान देवता ह्रीं बीजं ह्रीं शक्तिः क्रौं कीलकं क्रूं कवचं क्रें अस्त्राय फट्। श्रीगरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं विपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दृष्टाकरालवदनं भ्रिकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं
ईषणं भयनाशनं पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं शोकरं वक्त्रं कृष्णदीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं भयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तत्स्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशं कुशपर्वतं मुष्टिकौमोदकीं वृक्षं धारयन्तं कमण्डलुं हिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहं प्रीतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरं धरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चाश्यमच्युतमनेकं विचित्रवर्णवक्त्रं श्रीगणेशाय नमः। ॐ अस्य श्री पंचमुख हनुमत कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुख विराट हनुमान देवता ह्रीं बीजं ह्रीं शक्तिः क्रौं कीलकं क्रूं कवचं क्रें अस्त्राय फट्। श्रीगरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं विपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दृष्टाकरालवदनं भ्रिकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं ईषणं भयनाशनं पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं शोकरं वक्त्रं कृष्णदीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं भयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तत्स्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशं कुशपर्वतं मुष्टिकौमोदकीं वृक्षं धारयन्तं कमण्डलुं हिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहं प्रीतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरं धरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चाश्यमच्युतमनेकं विचित्रवर्णवक्त्रं श्रीगणेशाय नमः। ॐ अस्य श्री पंचमुख हनुमत कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुख विराट हनुमान देवता ह्रीं बीजं ह्रीं शक्तिः क्रौं कीलकं क्रूं कवचं क्रें अस्त्राय फट्। श्रीगरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी
यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं विपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दृष्टाकरालवदनं भ्रिकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं ईषणं भयनाशनं पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं शोकरं वक्त्रं कृष्णदीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं भयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तत्स्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशं कुशपर्वतं मुष्टिकौमोदकीं वृक्षं धारयन्तं कमण्डलुं हिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहं प्रीतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरं धरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चाश्यमच्युतमनेकं विचित्रवर्णवक्त्रं श्रीगणेशाय नमः। ॐ अस्य श्री पञ्चमुखहनुमतं कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पञ्चमुखविराट् हनुमान् देवता ह्रीं बीजं श्रीं शक्तिः क्रौं कीलकं क्रूं कवचं क्రైं अस्त्राय फट्। श्रीगरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं विपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दृष्टाकरालवदनं भ्रिकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं ईषणं भयनाशनं पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं शोकरं वक्त्रं कृष्णदीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं भयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तत्स्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशं कुशपर्वतं मुष्टिकौमोदकीं वृक्षं धारयन्तं कमण्डलुं हिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहं प्रीतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरं धरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चाश्यमच्युतमनेकं विचित्रवर्णवक्त्रम्